ಹರೇ ಶ್ರೀನಿವಾಸ ಕಾರ್ತೀಕ ಮಾಸದಲ್ಲಿ ದೇವರಿಗೆ ಆರ್ತಿಯನ್ನು ಮಾಡುವಾಗ ಹೇಳುವಂಥ ಸ್ತೋತ್ರ ದಾಮೋದರ ಸ್ತೋತ್ರ ಕೃತಿಧರ ಜಯ ದೇವೇಶ ವೇದ ವಿಬೋಧಕ ಕೂರ್ಮ ಸ್ವರೂಪ ಮಂದರ ಗಿರಿಧರ ಸೂಕರ ರೂಪ ವಿಧಾರಕ ಜಯ ದೇವೇಶ काञ्चनलोचन नरहरिरूपा दुष्टहिरण्यकभञ्जन जय भो जय जय वामन बलिविध्वंसिन् दुष्टकुलान्तकभार्गवरूपा जय विश्रवसत्सुत विध्वंसिन् जय कंसारे यदु जय देवकीनन्दन नन्दकुमारा जय गोवर्धनधरवत्सारे धेनुकभञ्जन जय कंसारे रुक्मिणिनायक जय गोविन्द सत्यावल्लभ पाण्डवबन्धो खगवरवाहन जयपीठारे जयमुरभञ्जन पार्थसखे त्वम् भौमविनाशक दुर्जन हारिन् पालक जय देवेश पूरित जय विश्वेश जयपुरुषोत्तमनित्यविबोधा का जय देव जयखरभञ्जनदेववरेण्या विधिभवमुखसुरसततसुवन्दित सकलसुरासुरनिग्रहकारिन् पूतनि मारण जय देवेश यत्प्रोविप्रममात्रा तदिदम् आकमलासनशम्भुविपाद्यम् सृष्टिस्थितिलय मृच्छति सर्वं स्थिरचरवल्लभसत्वं जय भो जयमलार्जुनभञ्जनमूर्ते जय गोपीकुचकुङ्कुमाङ्किताङ्गा पाञ्चाली परिपालन जय भो जय जय भो जय रासोत्सवरतलक्ष्मीश सतत सुखार्णव जय कञ्जाक्षा जय जननीकर सुबद्ध हरणानवनीतस्य सुरेश बालक्रीडन परजयभोत्वं जय भो त्वं मुनिवर वन्दित जय भो